वीरवर्मणि सावित्री पूजा समये वटुग्रहणे विनियोग। ॐ ह्रीं क्रीं दिव्य वटुकाय नमः। ॐ अतसि नमस्कार। अतसि कुसुमश्यामं पदमाख्य पितवाससं पदमं कृष्णधायतां नास्ति दुर्गतिः। भूर्भुवः स्वाहा चन्दनस्य महापुण्यं पवित्र पापनाशनं आपादहरति विष्णुं लक्ष्मी वर्षति सर्वदा सिन्दूरिव प्रार्थनेषु श्री नारायणाय सनतिर्विष्णु नमो नमः। ॐ सुमुखस्यैकदन्तस्य कपिलो गजकर्णक लम्बोदर विकष्टविघ्ननाश विनायक हर्वं स्थूलतनुगजेन्द्रवदनं लम्बोदर सुन्दरं प्रसन्देन मधुगन्धलुब्धं व्यालोलगण्डस्थलं दन्ताघातविदारितारिरुधिरै सिन्दूरशोभाकर वन्दे षडसुता मुकुन्दं सिद्धिपदकामदं गुरुस्वगणाधिपतये नमः। गणाधिपतये चरणारविन्दे ध्याये ध्यानपुष्पं समर्पयामि। नमस्करोमि। नमो नमः। ॐ ॐ ॐ गङ्गेश्च जमुनेश्चैव नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु कुरुक्षेत्र गया गङ्गा प्रभात पुष्कराणि चैतानि पूर्णतीर्थानि जलबिम्बा विद्महे मीनरूपा धीमहि तन्नो जल प्रचोदयात्। जलबिम्बा विद्महे मीनरूपा धीमहि तन्नो जल प्रचोदयात्। ଗୋଟେ ଗୋଟେ କଳସକୁ ପକେଇବା। ଓಂ ବାଣୀ ହିରଣ୍ୟଗର୍ଭଂ ନମଃ। ବାଣୀ ହିରଣ୍ୟଗର୍ଭଂ ନମଃ। ଉମା ମହେଶ୍ୱରାଭ୍ୟାଂ ନମଃ। ଶଚୀ ପୁରନ୍ଦ୍ରାଭ୍ୟାଂ ନମଃ। ମାତୃପିତୃଚରଣ କମଳେଭ୍ୟୋ ନମଃ। କୁଳ ଦେବତାଭ୍ୟୋ ନମଃ। ବାସ୍ତୁ ଦେବତାଭ୍ୟୋ ନମଃ। सर्वेभ्यो ग्रहेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो देवीभ्यो नमः। सर्वे ब्राह्मणेभ्यो नमः। एतत् प्रधान देवता श्री सावित्री देव्यै नमो नमः। सावित्री देव्यै नमो नमः। ॐ गणानां त्वां गणपतिगुं हवामहे प्रियाणां त्वां त्रिपतिगुं हवामहे। गणाधिपतये नमः। गणाधिपतये आवाहयामि अत्रागच्छत। भूर्भुवः वरुणाय नमः। वरुणाय आवाहयामि अत्रागच्छ। आदित्यादि नवग्रहेभ्यो नमः। आदित्यादि नवग्रहेभ्यो आवाहयामि अत्रागच्छ। इन्द्रादि दशदिक्पालेभ्यो नमः। इन्द्रादि दशदिक्पालेभ्यो आवाहयामि अत्रागच्छ। ग्रामदेवते नमः। ग्रामदेवते आवाहयामि अत्रागच्छ। घटस्य द्वाविंशदेवताभ्यो आवाहयामि अत्रागच्छ। मम पूजा ग्रन्थ आवाहन संस्थापन सन्निधान सन्निरोधन सकलीकरण अवगुण्ठन धेनु मुद्रांग महामुद्रांग प्रणमीकरण।